इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। संयुक्त अरब अमीरात देशस्य राष्ट्रपतिः शेख मोहम्मद बिन जायद अल नहयानः अद्य भारतस्य आधिकारिक यात्रायां नवदिल्लीम् अवतीर्णः। असौ प्रधानमन्त्रिणा मोदिना साकं करिष्यति द्वैपाक्षिकीं मन्त्रणाम्। भाजपा दलस्य कार्यकारी अध्यक्षः नितिन नवीनः राष्ट्रिय अध्यक्षपदार्थम् अद्य निजं नामाङ्कनं प्रास्तौ। विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् यत् पोलैण्ड देशेन आतंकवादं प्रति शून्य सहिष्णुता दर्शनीया। सहैव भारतस्य प्रतिवेशी आतंकवाद संरचनाय अपि तेन साहाय्यं न दातव्यम्। स्विट्जरलैण्ड देशस्य डावोस मध्ये अद्य विश्व आर्थिक मञ्चस्य 56 वार्षिकं सम्मेलनं समारभते। भारतादपि शताधिकाः अधिकारिणः भजन्ते भागम्। अपि च अन्ताराष्ट्रिय वार्तानाम् अनुसारेण स्वर्णस्य रजतस्य च मूल्यं संवर्ध्य नूतनां कीर्तिमत्तां समार्जयत्। अथ वार्ताः विस्तरेण। संयुक्त अरब अमीरात देशस्य राष्ट्रपतिः शेख मोहम्मद बिन जायद अल नहयानः अद्य प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः आमन्त्रणे भारतस्य आधिकारिक यात्रायां भारतं सम्प्राप्तः अस्ति। प्रधानमन्त्रिणा श्रीमोदिना विमानपत्तनं गत्वा एव तस्य स्वागत सत्कारः विहितः। अस्याः यात्रायाः अवसरे उभावपि नेतारौ उभयोः देशयोः समग्रमपि कार्यनीतिकं साहमत्यम् अग्रे वर्धयितुं चर्चा जातं करिष्यतः इति सम्भाव्यते। युगपदेव तौ परस्परं हितानां क्षेत्रीयेषु वैश्विकेषु च प्रकरणेषु अपि विचाराणां मिथः विनिमयमपि करिष्यतः। भाजपा दलस्य राष्ट्रिय अध्यक्षस्य निर्वाचनार्थं नामाङ्कनं नवदिल्लीस्थिते भाजपा मुख्यालये समनुष्ठितम्, यत्र नितिन नवीन वर्येण स्वकीयं नामाङ्कनं कृतमस्ति। ध्यातव्यमस्ति यत् निर्धारितस्य कार्यक्रमस्य अनुसारेण नामाङ्कनम् अद्य सायं 4 वादनं यावत् पञ्जीकरणीयम् आसीत्। एतदर्थं नैके केन्द्रीय मन्त्रिणः यथा अमित शाह, राजनाथ सिंह, भाजपाध्यक्षः जेपी नड्डा, नितिन गडकरी, जी किशन रेड्डी, मनोहर लाल खट्टरादिभिः सहिताः अन्ये चापि मन्त्रिणः मुख्यालयं प्राप्ताः आसन्। नामाङ्कनस्य प्रत्यावर्तनम् अद्य सायं 6 वादनं यावत् कर्तुं शक्यते स्म। नामाङ्कन प्रक्रियायाः सम्पूर्तेः अनन्तरं सत्याम् आवश्यकतायां मतदानं श्वः भविष्यति। नूतनस्य राष्ट्रिय अध्यक्षस्य आधिकारिकी घोषणा अपि तदानीम् एव विधास्यति इति सम्भाव्यते। विदेशमन्त्री डॉ एस जयशंकरः अद्य नवदिल्ल्यां पोलैण्ड देशस्य उपप्रधानमन्त्रिणा विदेशमन्त्रिणा च श्री रादोस्लाव सिकोर्स्की वर्येण साकं शिष्टाचार मेलनोपवेशनं व्यदधात्। उपवेशनस्य अवसरे भारत पोलैण्ड देशयोः द्विपक्षीय सम्बन्धानां परस्परं सहयोगस्य समकालिकान्तराष्ट्रिय प्रकरणानां च विषये विचार विमर्शः विहितः। अस्मिन् अवसरे उभाभ्यामपि नेतृभ्यां राजनीतिक आर्थिक वैश्विक मञ्चेषु सहयोगस्य सुदृढीकरणे सविशेषं बलं प्रदत्तम्। उपवेशनमिदं भारत पोलैण्ड देशयोः मैत्रीपूर्णाः सम्बन्धाः नवीनोच्चतां प्रति प्रापकः महत्वपूर्णः पदक्षेपः आमान्यते। विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् यत् पोलैण्ड देशेन आतंकवादं प्रति शून्य सहिष्णुता प्रदर्शयितव्या। सहैव भारतस्य सीमायाः पार्श्वे आतंकवाद संरचनायै अपि तेन साहाय्यं न दातव्यम्। तेन अग्रे प्रोक्तं यत् पोलैण्ड देशः भारतीयं क्षेत्रं परिचिनोति, अथ च भारतस्य पारे सीम आतंकवादस्य दीर्घकालिक संकट विषये सम्यक्तया अवगतः अस्ति। अद्य तत्र सम्पन्ने समुपवेशने पक्षद्वयेनापि क्षेत्रीयं वैश्विकं च घटनाक्रम विषयेषु विचारमन्थनानि कृतानि। ध्येयमस्ति यत् अत्र अवसरे डॉ जयशंकरः प्रोदयत् यत् सद्यः पूर्वमेव तेन न्यूयॉर्क, पेरिस स्थलेषु यूक्रेन संकटस्य विषये भारतस्य दृष्टिकोणः अपि प्रकाशितः आसीत्। तेन स्पष्टीकृतं यत् भारतं विरुध्य चयनात्मक लक्ष्य निर्धारणम् अन्याययुक्तम् अनुचितं च अस्ति। श्रूयतां तावत् किं ब्रूते मन्त्रिवरः। पिछले वर्ष न्यूयॉर्क में और इस वर्ष जनवरी में पेरिस में हमने यूक्रेन संघर्ष और इसके प्रभावों पर खुलकर अपने विचार साझा किए हैं। हमने बार बार इस बात पर बल दिया है कि भारत को चुनिंदा रूप से निशाना बनाना अनुचित और अन्यायपूर्ण है, और मैं आज फिर से इसे दोहरा रहा हूँ।
अमुना एतदपि प्रोक्तं यत् पोलैण्ड देशः केन्द्रीय यूरोप महाद्वीपे भारतस्य प्रमुखः व्यापार सहयोगी अस्ति। द्वयोः राष्ट्रयोः मध्ये द्विपक्षीय व्यापारः $7 अरब मूल्यतोऽपि अधिकः जातः अस्ति, यत्र विगते दशके एव प्रायः 200% वर्धनं दरीदृश्यते। भारतेन पोलैण्ड देशे $3 अरब मूल्यादपि अधिकः निवेशः कृतः वर्तते, येन तत्र नैकाः जीविकावसराः सृष्टाः सन्ति। भारतस्य दृढा आर्थिकी वृद्धि, महती आपण क्षमता, निवेश हितकर नीतयश्च पोलैण्ड देशस्य व्यावसायी जनेभ्यः भूरि अवसरान् प्रयच्छन्ति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले अथ च न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि श्रुतिगम्यो भविष्यति। स्विट्जरलैंड देशस्य डावोस मध्ये अद्य विश्व आर्थिक मञ्चस्य 56 वार्षिकं सम्मेलनं प्रारभते। एतस्मिन् सम्मेलने 300तोऽपि अधिकाः वैश्विकाः नेतारः प्रतिभागितां कुर्वन्ति। भारतादपि शताधिकाः CEO अधिकारिणः बृहत् प्राशासनिकं प्रतिनिधिमण्डलीयं दलं 5 दिवसीय सम्भाषणोपवेशने सम्मिलितमस्ति। केन्द्रीय मन्त्री अश्विनी वैष्णवः, प्रह्लाद जोशी, के राममोहन नायडू चेति मन्त्रिणः द्वैपाक्षिकानि उपवेशनानि अपि तत्र आचरिष्यन्ति। अनेन साकमेव महाराष्ट्रस्य, आन्ध्रप्रदेशस्य, मध्यप्रदेशस्य, असमस्य, झारखण्डस्य च मुख्यमन्त्रिणोऽपि निज निज राज्येषु सम्भावित निवेशस्य समानयनार्थं तत्र उपस्थिताः भविष्यन्ति। विभिन्न राज्य सर्वकाराणां मण्डपाः अपि तत्र सुसज्जीकृताः सन्ति, येषु कर्णाटकम्, उत्तरप्रदेशः, केरलं, तेलंगाना चेति राज्यानि सम्मिलितानि सन्ति। ध्येयमस्ति यत् एषः मञ्चः वैश्विक व्यापारस्य, निवेशस्य च अवसराणां संवर्धनार्थं महत्वपूर्णः अवसरः वर्तते। अन्ताराष्ट्रिय वार्तानाम् अनुसारेण स्वर्णस्य, रजतस्य च मूल्यं संवर्ध्य नूतनां कीर्तिमत्तां समार्जयत्। एतत् मूल्यवर्धनम् अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्पेण प्रदत्तस्य नवीन शुल्कस्य टैरिफ इत्यस्य तर्जनायाः अनन्तरं दृष्टिपथम् आयातमस्ति। मल्टी कमोडिटी एक्सचेंज इत्यत्र 10 ग्राममितस्य स्वर्णस्य भारस्य मूल्यं 5,944,000 ₹1,00,000 प्राप्तमस्ति, यद्धि प्रतिशतं 0.68 वृद्धि वर्तते। अपरत्र च 1 किलोग्राम भारस्य रजतस्य मूल्यं 400,03,00,000 जातमस्ति। एवं रजतस्य मूल्ये प्रतिशतं 0.39 उच्छलनं पञ्जीकृतमस्ति। विशेषज्ञानां मन्तव्यमस्ति यत् वैश्विक आर्थिक अनिश्चिततानां, वाणिज्यिक चिन्तानां च कारणेन निवेशकाः सुरक्षितान् महार्गान् धातून् प्रति आकर्षिताः जाजायमानाः सन्ति, येन स्वर्णमूल्यं, रजतमूल्यं च निरन्तरं समुच्छलति। एषा प्रवृत्तिः आगामि कतिपयकालं यावत् आपाणं प्रभावितं करिष्यति। कृषक कल्याण मंत्रिणा शिवराज सिंहेन कांग्रेस दलम् अधिक्षिप्तं यत् विकसित भारत जी अधिनियमस्य प्रकरणे कांग्रेस दलं देशवासिषु भ्रान्तिं जनयति। नवदिल्ल्यां चौहानवर्यः प्रत्यपादयत् यत् मनरेगा योजनायाः अन्तर्गतं कांग्रेस दलेन प्रदत्ताः अधिकाराः केवलं कर्गदेषु एव निजम् अस्तित्वं धारयन्ति स्म, वास्तविक धरातले नासीत् तेषाम् अस्तित्वम्। कांग्रेस दलेन स्वकीया विचारधारा, आदर्शाः, सिद्धान्ताश्च परित्यक्ताः सन्ति, अथ च देशस्य विकासेन तथा निर्धनानां कल्याणेन साकं कांग्रेसस्य नास्ति कोऽपि सम्बन्धः इत्यपि तेन आरोपितम्। रक्षामन्त्रालयेन प्रतिपाद्यते यत् एतस्मिन् वर्षे नवदिल्ल्यां कर्तव्यपथे आयोक्ष्यमाणं 77तमं गणतन्त्रदिवसीयं सैन्यप्रयाणम् अवलोकयितुं प्रायः 10,000 मिताः विशिष्टाः अतिथयः आमन्त्रिताः सन्ति। एतेषु अतिथिषु आयसर्जने, जीविकासर्जने च उत्कृष्टकार्यकर्तारः, श्रेष्ठाः नवोन्मेषकाः, स्टार्टअप प्रतिनिधयः, स्वयं सहायता समूहानां सदस्याः, विभिन्नानां सर्वकारीय योजनानाम् उत्कृष्टलाभार्थिनश्च समाविष्टाः सन्ति। एतद् अतिरिच्य विश्व पैरा एथलेटिक्स चैंपियनशिप स्पर्धायाः विजेतारः अपि अस्य अन्तर्गतं समाविष्टाः भविष्यन्ति। अस्य आयोजनस्य उद्देश्यः राष्ट्रनिर्माणे योगदानकर्तॄणां सम्माननम् इति वर्तते। इति वार्ताः।